गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्री महागणाधिपतये नमः। श्री गुरुभ्यो नमः। हरिः ॐ। ఒకసారి అందరూ కలిసి నిన్న చెప్పుకుందాకా చదువుకుందాం. ఓం తచ్చమ్య రావృణీమహే गातुं यज्ञाय पतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्ति। हरिः ॐ। सहस्रशीर्ष पुरुषः सहस्राक्ष सहस्रपात् भूमिं विश्वतो वृत्वा अत्यतिष्ठ दशाङ्गुलम् ये वेदगुं सर्वं यद्भूतं यच्च भव्यम् उतां त्वस्येषानः एदन्नातिरो एतावानस्य महिमा अतो ज्यायागुंश्च पुरुषः पादोऽसि विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वदैत्पुरुषः पादोऽस्येह भवात् पुनः सासेनानशने अभि तस्मात् विराड जायत विराजो अधिपुरुषः स जातो चरिष्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्य शीदाद्यम् ग्रीष्मयुद्धं शरद्धभिः सप्तास्यासं परिधयः त्रिसप्तः समिधः कृतः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमक्रतः देवा अयजन्त साचार्षयश्च ये तस्मात् यज्ञः सर्वहुतः संभृतं पृषदात्यं
पशुगुस्सागुश्चक्रे वायुव्यान आरण्यान् तस्मात् यज्ञात् सर्वहुताः सामा यज्ञिरे छन्दागुंसि जग्निरे तस्मात् निर्जुस्तस्मात् अजायत तस्मादस्व अजायन्त एके चोभयादतः गावो हजग्निरे तस्मात् जाता अजावयः यत्पुरुषं यदधो कतिधा व्यकल्पयन् मुखं किमस्य बाहु कावूरूपादावुच्येते ब्राह्मणो मुखमासीत् बाहुराजन्यः कृतः पुरुतदस्य वैश्यः पद्भ्यां शूद्र अजायत चन्द्रमा मनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर ఇంతవరకు చదివావా నేను చెప్పుకుందామా కదా చెప్పేదా చదవండి అయితే అంతరిక్షం శీర్షోద్యో సమవర్తత పద్భ్యాం भूमिर्दिशस्रोत्रात् तथा लोकान् अकल्पयन् ఇక్కడ ఆపుదాం. ఇక్కడి నుంచి మళ్ళీ నేను చెప్తాను. కొత్తగా నేర్చుకున్న వాళ్ళకి ఏమైనా డౌట్ ఉందా? బాగానే ఉందా? వేదాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते धाता पुरस्तात् यमुदा जहार धाता पुरस्ताद्यमुदा जहार
Sakra Pravidvan Pradisaschatasraha Tamevam Vidvan Amruta iha bhavati Nanya pantha Ayanaya vidyate Yagnena yagnamayajanta devaha Tani dharmani Prathamanyasan Tehanakam Mahimanas sachante Yatra purve Sadhya santi deva Mala Vedahametam purusham mahantam Aditya varnam Tamasastu pare Sarvani rupani Vichitya dhiraha Namani krutva Abhivadanyadase Dhata purastadyamuda jahara Dhata purastadyamuda jahara Sakra pravidvan Pradisaschatasraha Sakra pravidvan Pradisaschatasraha Tamevam vidvan amruta Iha bhavati Nanya pantha Ayanaya vidyate
यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः मला वेदाहमेतम् पुरुषं महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते धाता पुरस्तात् यमुदा जहार धाता पुरस्तात् यमुदा जहार शक्रप्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः
Vedahametam Purusham Mahantam Aditya Varnam Tamasastu Pare Aditya Varnam Tamasastu Pare Sarvani Rupani Vichitya Dhiraha Namani Krutva Abhivadanyadaste Dhata Purastadyamuda Jahara Sakra Pravidvan Pradisatyatasra Sakra Pravidvan Pradisatyatasra Tamevam Vidvan Amruta Iha Bhavati Nanya Pantha Ayanaya Vidyate Yagnena Yagnamayajanta Devaha Tani Dharmani Prathamanyasan Te hanakam mahimanas sachante Yatra purve Sadhya santi deva Yatra purve sadhya santi devaha Vedahametam Purusham Mahantam Aditya Varnam Tamasastu Pare Sarvani Rupani Vichitya
धीरः नामानि कृत्वा अभिवदन्यदास्ते धाता पुरस्ताद्य मुदा जहार चक्र प्रविद्वान् प्रदिशत्यतस्रा तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः వేదాహమేత నుంచి ఒకసారి చదవండి అందరూ కలిసి నెక్స్ట్ చెప్పుకుందాం అద్భ్యః సంభూతః పృథివ్యైరసాచ్చ विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य
Visvamājanamagre Vedahametam Purusham Mahantam Adityavarnam Tamasah Parasat Tamevam Vidvan Amruta iha bhavati Nanya pantha Vidyate Ayanaya vidyate Vidyate ayanaya Nanya pantha Vidyate ayanaya Prajapatiscarati Garbhe antaha Ajayamano Bahudha vijayate Tasya dhiraha Parijananti yonim Marichinam Padamichanti Vedasaha Yo devebhya atapati Yo devanam purohita Purvo yo devebhyo jataha Namo ruchaya brahmaye Rucham brahmam janayantaha Deva agre tadabruvan Deva agre tadabruvan Yasvaivam brahmano Vidyat
tasya deva asanvase Hrischate Lakshmischa patnyo Ahoratre parsve Nakshatrani rupam Asvinau vyatam Ishtam manishana Abum manishana Sarvam manishana Mala Adbhyas sambhotah Prithivye rasacha Vishvakarmana samavartatadi Tasya tvashta Vidadhadrupameti Tatpurushasya Visvamajanamagre Vedahametam Purusham Mahantam Adityavarnam Tamasah parasat Tamevam vidvan amruta iha bhavati Nanya pantha Vidyate ayanaya Nanya pantha vidyate ayanaya Prajapatiscarati Garbhe antaha Prajapatiscarati garbhe antaha Prajapatiscarati Garbhe antaha
प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाणा अमुं मनीषाणा सर्वं मनीषाणा
तच्छमिरा निमित्तदान्तरं कलसि ॐ तच्छं यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः स्वस्ति वासुदेव वासुदेव वासुदेव